ॐ तदेव लग्नं सुदिनं तदेव तारावलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतेतैङ्ग्रियुगं स्मरामि मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलायतनो हरि हरे ॐ मा स्वतिनेन्द्रो वृधस्रवाः स्वतिनः पोखा विश्ववेदाः स्वतिनदारिजो हरिशणेमिः स्वतिनो बृहस्पतिर्दधातु द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेद्यों शान्तिः शान्तिः सुशान्तिर्भवतु सर्वार्ष्ट शान्तिर्भवतु हरेः ॐ मा पूर्णस्वादित्या रुद्रावसवः समिन्धतां पुनर्ब्रह्माणो वसुनीथजगे घृतेन तं त्वं वं वर्धय स्वसत्याः शन्तु यजमानस्य कामाः दीर्घायुस्तौखदे खनिता यस्मै चत्वाखणाम्यहं मातो तं दीर्घायुर्भूत्वा शदबलशाभिरोहता तो मन्त्रार्था सफला सन्तो पूर्णा सन्तो मनोरथा शत्रुणां बुद्धिनाशाय मित्राणां उदयस्तव यं यं चिन्त्य कामं तं तं प्राप्नोति निश्चितं परमं ऐश्वर्यमतुलं प्रावश्यते भूतले पुमान् आयुष्यम् आरोग्यम् उच्चपदारूढं सर्वान् कामाश्च प्रदेहि मे मम सकलयजमानस्य सकलकामनासिद्ध्यर्थनिमित्तिकभावार्थकी नाथ प्रसादेन तत मम यजमानस्य सकलकामनासिद्ध्यर्थनिमित्तिकस्तवन्नहं करिष्ये।